आनन्दमयोऽभ्यासात्। अस्मिन् अधिकरणे कश्चन विशेषः। सूत्रं द्वेधा योज्यते, परन्तु वर्णकभेदः इति व्यवहारो नास्ति। वर्णकभेदः इति व्यवहारः कुत्र भवति इत्युक्ते, योजनाद्वयमपि सिद्धान्तिनाम् अभिमतं चेत् वर्णकद्वयम् इति व्यवहारः भवति। अत्र तु एका योजना वृत्तिकारीयाणां योजना। वृत्तिकाराः इति भाष्यकाराणां पूर्वतनाः केचन आसन्, प्रायेण उपवर्षाचार्यः इति केचन, तेपि अद्वैतिन एव, अद्वैतमार्गमेव अनुसरन्तः भवन्ति। कदाचित् किञ्चित् प्रकारान्तरेण योजयन्ति, तत्र भाष्यकाराः तां योजनां कदाचित् निराकुर्वन्ति, तावदेव। एवञ्च अद्वैतिन एव, परन्तु किञ्चित् मतान्तरं नाम सिद्धान्तभेदो न, योजनान्तरं प्रदर्शयन्ति। तद् योजनान्तरम् अनुपपन्नम् इति मत्वा भाष्यकाराः खण्डयन्ति इति अस्ति। तर्हि अत्र एतेषां सूत्राणां प्रथमतः वृत्तिकाररीत्या योजनां प्रदर्श्य अनन्तरं तत् खण्डयित्वा भाष्यकारैः स्वमतम् अन्ते प्रस्तूयते इति क्रमः अस्ति। कः अत्र मतभेदः जातः इत्युक्ते, वृत्तिकारैः आनन्दमयः इति परमात्मा गृहीतः। तैत्तिरीयके पञ्चकोशप्रकरणम् अत्र विचारविषयः। अत्र अन्योन्तर आत्मा आनन्दमयः इत्यत्र आनन्दमयपदस्य अर्थः परमात्मा इति गृहीत्वा सूत्रं तदनुसारेण वर्तते इति तथा योजयन्ति। आनन्दमयोऽभ्यासात् इति आरभ्यते सूत्रं। तत्र तथा योजितं वा? प्रौढिवादेन कृतं स्यात्, तेषां तु मतं तथा इति न भवितुमर्हति। तं सन्दर्भम् एकवारं प्रदर्शयतु, तत्र अभिप्रायविशेषः अन्यः अस्ति वा इति द्रष्टव्यं। सामान्यतस्तु भाष्यकारमतं नाम आनन्दमयपदार्थः कोश एव। कोशरूपेण चत्वारः कोशः, तदनन्तरं पञ्चमः कोशः ब्रह्ममयः, ब्रह्मस्वरूपः। तर्हि तत्रत्य स्थितिं दृष्ट्वा तथा कृतं स्यात्। इदानीं किं भवति, आनन्दमयः इति यत्र कुत्रचित् वेदे आगच्छति तत्र सर्वत्र कोशपरत्वं तस्य वक्तव्यम् इति न विचारस्य विषयः। अत्र अस्मिन् प्रकरणे अस्मिन् वाक्ये तावदेव। एवं खलु, इदानीं ब्रह्म आनन्दमयं वा जीवः आनन्दमयो वा इति तत्त्वविचारो न अत्र। शब्दस्य अर्थः कथं ग्राह्यः इत्यत्रैव विचारः गच्छति। आनन्दमयत्वमस्ति वा न वा इति विचारो न, प्रमेयविचारो न, प्रमाणविचारो नाम वाक्यस्य योजना कथं कर्तव्या इत्यत्रैव किल चिन्ता प्रवर्तते। तथा सति पञ्चकोशप्रक्रियायाम् अन्योन्तर आत्मा आनन्दमयः इत्यत्र अत्र कोशः उक्तो वा अथवा शुद्धं ब्रह्म उच्यते वा इति विचार्यमाणे अत्र कोश एव उक्तः इति पूर्वपक्षं विधाय, तथा नास्ति, परमात्मा उच्यते, परमात्मा एव ब्रह्मैव, शुद्धं ब्रह्मैव उच्यते। वृत्तिकाराणां मतम् इति वृत्तिकाराणां मतं। ते कुतः एवं वदन्ति इत्युक्ते, सूत्रं तदनुगुणमस्ति। आनन्दमयः परमात्मा कुतः अभ्यासात् इति अस्ति किल। पौनपुन्येन आनन्दमयस्य अभ्यासो वर्तते। अभ्यासरूपतात्पर्यलिङ्गेन आनन्दमयः तस्माद्वा एतस्मात् विज्ञानमयाद् अन्योन्तर आत्मा आनन्दमयः इत्यत्र श्रुत्या उच्यमानः आनन्दमयपदार्थः परमात्मा एव इति सूत्रार्थो लभ्यते किल।
एतत् स्वारस्येन वृत्तिकारैः तथा योजितं भाष्यकारैः तर्हि सूत्राणां कथं योजनं क्रियते इति एतत् सर्वं पश्चात् वक्तव्यमस्ति इदानीं न अधिकरणम् आरभ्यते इदानीम् अकस्मात् इति न गतम् ईक्षत्यधिकरणं समाप्तं तद् वक्तव्यं तदस्माभिः पृथगेव वक्तव्यं सूत्रम् अकस्मात् आरब्धमिति न पूर्वाधिकरणं समाप्तम् इदानीम् अन्यत् अधिकरणम् आरभ्यते तावदेव तस्मिन् अधिकरणे सिद्धान्तसूत्रमिदं सिद्धान्तेन आरम्भः क्रियते ईक्षतेर्नाशब्दमित्यपि सिद्धान्तेनैव आरम्भः कृतः अत्रापि सिद्धान्तेन आरम्भः क्रियते तर्हि अस्य सिद्धान्तस्य कृते अपेक्षितः पूर्वपक्षः अस्माभिः स्वयमेव ऊहनीयः उत्सूत्रं पूर्वपक्षः इति उच्यते उत्सूत्रं पूर्वपक्षः उत्सूत्रं सूत्रात् बहिः सूत्रात् बहिः पूर्वपक्षः एवं व्यवहारः भवति तर्हि सिद्धान्तसूत्रेण आरम्भः इति कृत्वा ततः पूर्वं पूर्वपक्षसूत्रं सूत्रकारेण नोक्तं तर्हि अस्माभिरेव उद्भावनीयम् इति सूत्रं नापेक्ष्यते परन्तु पूर्वपक्षस्तु वक्तव्यः सम्प्रदायानुसारेण ज्ञातव्यः अधिकरणभेदस्तु सम्प्रदायमुखेनैव ज्ञातुं शक्यते इदानीं पश्यामः प्रथमतः वृत्तिकाराणां योजनाम् अनुसृत्य आनन्दमयः परमात्मा इति समर्थ्यते परमात्मा आनन्दमयः इति न आनन्दमयः परमात्मा एवं आनन्दमयशब्दप्रतिपाद्यः अस्मिन् श्रुतिवाक्ये परमात्मा इति विचारः एवं परमात्मा आनन्दमयो भवति वा न वा इति विचारो न परमात्मा आनन्दमयो भवति वा न वा इति अस्मिन् अधिकरणे विचारो न आनन्दमयपदवाच्यः अस्मिन् श्रुतिवाक्ये तदपि वक्तव्यम् अन्यत्र किम् इति न अस्मिन् सन्दर्भे श्रुतिवाक्ये आनन्दमयशब्देन बोध्यः परमात्मा भवति वा न वा इति सन्देहे न भवति इति पूर्वपक्षं प्रापय्य परमात्मा एव इति वृत्तिकारैः सिद्धान्तः कर्तव्यः तदा सर्वमग्रे वक्ष्यते आनन्दमयोऽभ्यासात् तैत्तिरीयके अन्नमयं प्राणमयं मनोमयं विज्ञानमयं च अनुक्रम्य आम्नायते तस्माद्वा एतस्माद् विज्ञानमयादन्योन्तर आत्मा आनन्दमयः इति तत्र संशयः किमिह आनन्दमयशब्देन परमेव ब्रह्म उच्यते यत् प्रकृतं सत्यं ज्ञानमनन्तं ब्रह्म इति प्रकृतं तदेव किल तस्य लक्षणेन ब्रह्मविदाप्नोति परम् इति उक्त्वा तस्य सत्यं ज्ञानमनन्तं ब्रह्म इति लक्षणं सङ्कीर्त्य तस्यैव निरूपणाय इदं प्रकरणम् आरब्धमस्ति इति स्थिते प्रकृतं ब्रह्म सत्यं ज्ञानम् इत्यनेन सूत्रेण सूत्रसदृशेन वाक्येन श्रुतिवाक्येन प्रकृतं ब्रह्म सूत्रम् इति वर्तते सूत्रसदृशमिदम् इति भाष्यकारैरुक्तं तत्र प्रकृतं ब्रह्म तस्य बोधनाय पञ्चकोशप्रक्रिया आनीता पञ्चकोशानां निरूपणम् आगतम् इदानीं पञ्चकोशाः इति न वक्तव्यम् इति चत्वारः एव कोशाः पञ्चमस्तु न कोशः किन्तु ब्रह्मैव कोश इति कदा वक्तव्यम् आच्छादकत्वे सति कोश इति वक्तव्यं तत्र स्थूलशरीरं प्राणः मनः विज्ञानम् एतत् सर्वं कोशः इति उच्यताम् आनन्दोपि कोशः इत्येव सिद्धान्ते परमसिद्धान्ते इदानीं वृत्तिकारमतरीत्या आनन्दस्तु कोशो न वस्तुगत्या किमुच्यते स्थूलशरीरम् अन्नमयकोशः सः अध्यासवशात् आत्मस्वरूपम् आच्छादयति अध्यासवशात् तादात्म्याध्यासवशात् आत्मस्वरूपम् आच्छादयति इति कृत्वा कोशः एवं रीत्या अन्येषामपि निरूपणं कर्तव्यं तत्र विज्ञानमयशब्दपर्यन्तमेव कोशप्रतिपादनम् अनन्तरम् आनन्दमयशब्दस्तु कोशं न प्रतिपादयति किन्तु सर्वान्तरं ब्रह्मतत्त्वं प्रतिपादयति इति वृत्तिकाराणां मतम् आगच्छति तत्र सन्देहः आदौ क्रियते किमिह आनन्दमयशब्देन परमेव ब्रह्म उच्यते यत् प्रकृतं सत्यं ज्ञानमनन्तं ब्रह्म इति किं वा अन्नमयादिब्रह्मणः अर्थान्तरमिति अन्नमयादिवत् ब्रह्मणः अर्थान्तरमिति अन्नमयादिवत् ब्रह्मणः अर्थान्तरं ब्रह्मणः अपेक्षया अर्थान्तरं ब्रह्म भिन्नमेव किमपि उच्यते वा
इति यथा अन्नमयः इत्यत्र ब्रह्म नोच्यते किन्तु एवं जीवः इत्युक्ते तादात्म्याध्यासं जीवतादात्म्यविशिष्टम् आत्मतादात्म्यविशिष्टं शरीरमुच्यते सूक्ष्म किमपि शरीरमुच्यते तावदेव आत्मसूक्ष्मशरीरं न स्थूलमेव शरीरमुच्यते अन्नमयशब्देन सूक्ष्मशरीरं अन्नमयशब्देन स्थूलशरीरम् आत्माध्यासविशिष्टं स्थूलशरीरम् एवमेव आत्माध्यासविशिष्टं विशिष्टाः प्राणाः इत्यादि तत्र तेषां मध्ये किं किं योजनीयम् इत्येतत् सर्वं तत्रैव स्पष्टम् एते सर्वे तु मुख्यात्मानः न भवन्ति अमुख्यात्मानः अध्यासविशिष्टं स्वरूपं प्रतिपादयति इति कृत्वा मुख्यात्मा तु न भवति इति अन्नमयादिवत् ब्रह्मणः अर्थान्तरब्रह्मापेक्षया अन्यदेव अत्र उच्यते वा इति सन्देहः किं तावत् प्राप्तम् इत्युक्ते ब्रह्मणः अर्थान्तरम् अमुख्यः आत्मा आनन्दमयः स्यात् इति पूर्वपक्षः क्रियते आनन्दमयशब्देनापि ब्रह्म नोच्यते किन्तु अर्थान्तरमेव उच्यते इति पूर्वपक्षः कस्मात् अन्नमयाद्यमुख्यात्मप्रवाहपतितत्वात् अन्नमयाद्यमुख्यात्मप्रवाहपतितत्वात् इत्युक्ते अनेन अत्र किमुच्यते प्रायपाठः अन्नमयादयः अमुख्यात्मानः भवन्ति अन्नमयः मुख्यात्मा नास्ति प्राणमयः नास्ति मनोमयः नास्ति विज्ञानमयः नास्ति इति स्थिते एतेषां सर्वेषाम् अमुख्यात्मत्वात् तत्क्रमेण अयमपि पठ्यते तस्मिन् सन्दर्भे अयमपि पठ्यते आनन्दमयोपि पठ्यते इति कृत्वा सोऽपि अमुख्यात्मा एव भवितुमर्हति न तु मुख्यात्मा इति पूर्वपक्षः अनेन अत्र अर्थान्तरम् इत्यस्य कः अर्थः अन्यपदार्थः इत्यर्थः अन्यः अर्थः अर्थान्तरं ब्रह्मणः अपेक्षया अन्यः अर्थः अन्यः पदार्थः ब्रह्मणः अपेक्षया अर्थान्तरं ब्रह्म न इत्यर्थः तावदेव अत्र संगतिः सूचिता पूर्वाधिकरणापेक्षया पूर्वाधिकरणे ईक्षत्यधिकरणे अत्र गौणेक्षणप्रायपाठः गौणम् ईक्षणं तेज आदीनाम् ईक्षणं तत्तेजो ऐक्षत ता आप ऐक्षन्त इत्यादि गौणेक्षणप्रायपाठवशात् सत्पदार्थस्यापि ईक्षणं गौणमेव इति पूर्वपक्षे प्राप्ते तथा न भवति यद्यपि प्रायपाठः तत्र अस्ति परन्तु प्रायपाठस्तु तत्र नियामको न गौणश्चेन्न आत्मशब्दात् तत्र मुख्यमेव इदम् ईक्षणम् इत्यत्र नियामकम् अन्यदस्ति अनेकानि नियामकानि सन्ति इति नियामकानि प्रदर्शितानि तन्निष्ठस्य मोक्षोपदेशः इत्यादयः अनेके नियामकाः प्रदर्शिताः एवञ्च ईक्षणं गौणम् इत्यत्र पूर्वपक्षिणां युक्तिः का आसीत् इयमेव युक्तिः गौणेक्षणप्रायपाठो वर्तते इति परन्तु सा युक्तिः दुर्बला इति कृत्वा त्यक्ता सिद्धान्तिनः कुतस्त्यक्ता इत्युक्ते अत्र मुख्यमेव ईक्षणं विवक्षितम् इत्यत्र किमस्ति नियामकं वर्तते अनेकविधं नियामकमस्ति इति कृत्वा तत्र तत् सिद्धान्तः कृतः इदानीम् अत्र किं क्रियते पूर्वाधिकरणे नियामकस्य सत्त्वात् तथा सिद्धान्तः अस्तु अत्र तु किमपि नियामकं नास्ति गौणात्मप्रवाहः अमुख्यात्मप्रवाहः पतितत्वम् अत्रापि अस्ति तर्हि आनन्दमयोपि अमुख्यात्मा इति प्रतिभाति तत्र तत्परित्यागे किमपि प्रमाणं नास्ति इति मन्वानः पूर्वपक्षं करोति तर्हि प्रत्युदाहरणसङ्गतिः इति उच्यते प्रत्युदाहरणसङ्गतिः इत्युक्ते पूर्वाधिकरणे तथा अस्तु अत्र तु तथा न भवति इति विपरीतं पृच्छति चेत् प्रत्युदाहरणसङ्गतिः पूर्वाधिकरणे यथा निर्णीतं तथैव अत्राप्यस्तु इत्युक्ते दृष्टान्तसङ्गतिः अत्र पूर्वपक्षी कथं पृच्छति पूर्वपक्षिणां
निरूपणं समीचीनं वा इति न चिन्तनीयं पूर्वपक्षी कथं पृच्छति इति आलोचनीयं यद्यपि अत्र किमपि नियामकं नास्ति इत्युक्ते अस्ति नियामकम् इति किल अग्रे वक्ष्यते परन्तु पूर्वपक्षी प्रश्नकाले अत्र किमपि नियामकं नास्ति इति मन्यते अमुख्यात्मप्रवाहपतितस्य आनन्दमयस्यापि अमुख्यात्मत्वमेव कुतः तस्य आनन्दमयस्य तु मुख्यात्मत्वम् इति निरूपयितुं विशिष्य किमपि नियामकं नास्ति तस्मात् आनन्दमयशब्दप्रतिपाद्यः अमुख्यात्मा एव इति सावधानतया ज्ञातव्यं वृत्तिकारीयपूर्वपक्षः एवं तत्र सिद्धान्तिनाम् अपेक्षितयुक्तिः इयं भवति अयं सिद्धान्तः इति न अस्तु सिद्धान्तस्यैव युक्तिः इयं भवति सिद्धान्तस्यैव युक्तिः सिद्धान्तस्तु ब्रह्म अत्र न प्रतिपाद्यते अग्रे प्रतिपाद्यते इति ब्रह्मपुच्छं प्रतिष्ठा इत्यत्र ब्रह्मणः प्रतिपादनमस्ति इति सिद्धान्तः परमसिद्धान्तः इदानीं वृत्तिकारमतं तत् भाष्यकारमतं विस्मर्तव्यम् इदानीम् आनन्दमयः परमात्मा इति निर्णयितुं प्रथमतः विचारः क्रियमाणः अस्ति अस्माभिः अन्नमयाद्यमुख्यात्मप्रवाहपतितत्वात् अथापि स्यात् सर्वान्तरत्वात् आनन्दमयो मुख्य एव आत्मा इति सिद्धान्ती पृच्छति सर्वान्तरत्वात् आनन्दमयः मुख्य एव आत्मा भवितुमर्हति किल इति नियामकमस्ति किल अत्र इति सिद्धान्ती पृच्छति कुतः इत्युक्ते यद्यपि अमुख्यात्मप्रवाहपतितत्वमस्ति तथापि आनन्दमयम् उक्त्वा श्रुतिः उपसंहरति इतोपि अस्यापि अन्यः अन्तरात्मा वर्तते इति न वदति एतावत्पर्यन्तं तस्य अन्योऽन्तर आत्मा तस्यापि अन्यः अन्तरः आत्मा तस्यापि अन्यः इत्युक्त्वा आनन्दमयपर्यन्तम् आगत्य इतः परम् अस्यापि अन्यः अन्तरः आत्मा इति अन्तरात्मा वर्तते इति न वदति किल तर्हि अयमेव सर्वान्तरः सर्वेषाम् अपेक्षया अन्तरतमः पदार्थः तस्यैव आत्मत्वं वक्तव्यं सोऽपि यदि मुख्यात्मा न स्यात् तर्हि कः अन्यः मुख्यात्मा भवति तर्हि मुख्यात्मा नाम कोऽर्थः उपक्रमे सत्यं ज्ञानम् अनन्तं ब्रह्म इति वाक्येन उपस्थापितम् आत्मतत्त्वम् इदम् आत्मतत्त्वं कुत्र उच्यते इति वक्तव्यम् आनन्दमयवाक्येन उच्यते इति यदि न स्वीक्रियेत तर्हि इतः परम् अग्रे समाप्तम् अग्रे अन्यदेव वर्तते तस्मात् आनन्दमयस्य आत्मत्वं वक्तुं नियामकम् अस्ति इति चेत् तत्र खण्डयति पूर्वपक्षी न स्यात् प्रियाद्यवयवयोगात् शारीरत्वश्रवणाच्च इति प्रियाद्यवयवयोगात् शारीरत्वश्रवणाच्च इति युक्तिद्वयम् उपपादयति मुख्यश्चेदात्मा आनन्दमयः स्यात् न प्रियादिसंस्पर्शः स्यात् मुख्यस्य आत्मनः प्रियादिसंस्पर्शः नास्ति अत्र तु प्रियमेव शिरः इत्यादिना प्रियादीनाम् अवयवत्वेन कल्पनं क्रियते इह तु तस्य प्रियमेव शिरः इत्यादि श्रूयते तस्य प्रियमेव शिरः इत्यादि श्रवणेन किं भवति तस्य प्रियमस्ति इति ज्ञायते तस्य यत् प्रियं तत् शिरः इति खलु कल्पनं शिरस्त्वं कल्प्यते प्रिये प्रियम् इति कश्चित् पदार्थः तस्य वर्तते तत् शिरः इति शिरः इति अंशः काल्पनिकः भवतु प्रियम् इति वस्तुगत्या अपेक्षते किल प्रियम् इति वास्तविकम् अपेक्षते नाम व्यावहारिकम् अपेक्षते तर्हि तत् कस्य भवति परमात्मनः नाम मुख्यस्य आत्मनस्तु न भवति शुद्धस्य परमात्मनः प्रियम् अप्रियम् इत्यादिकं नास्ति न च द्वेष्योऽस्ति न प्रियः अतः प्रियादिकं नास्ति प्रियादिसंस्पर्शो नास्ति आवरणपूर्वक अध्यासाभावात् मिथ्याज्ञानाभावात् अतः अयं मुख्यः आत्मा भवितुं नार्हति इति पूर्वपक्षी पृच्छति शारीरत्वञ्च श्रूयते शारीरत्वं श्रूयते इत्यस्य अर्थः तस्य एष एव शारीर आत्मा यः पूर्वस्य इति शारीरत्वं श्रूयते अयं पूर्वस्य
शारीरः आत्मा इत्यपि श्रूयते। एतावत्पर्यन्तं तथैव आसीत्। अन्नमयस्य शारीरः आत्मा प्राणमयः, प्राणमयस्य शारीरः आत्मा अन्तरात्मा इत्यर्थः। मनोमयः, मनोमयस्य शारीरः आत्मा विज्ञानमयः, विज्ञानमयस्य शारीरः आत्मा आनन्दमयः इति। तदुक्तं तस्य एष एव शारीर आत्मा यः पूर्वस्। अत्र इदं वाक्यं द्वेधा योजनीयमस्ति। इदानीम् एका योजना प्रदर्श्यते, भाष्यकारैः पश्चात् अन्या योजना प्रदर्श्यते। इदानीं का योजना ज्ञातव्या इति अत्र लिखति। तस्य पूर्वस्य विज्ञानमयस्य एष एव शारीरः आत्मा यः एषः आनन्दमयः इति। तस्य एष एव शारीरः आत्मा यः एषः इति योजनीयं। यः एषः आनन्दमयः सः पूर्वस्य शारीरः आत्मा, एवम् उद्देश्यविधेयभावः। इदानीं किं लब्धं? तस्य पूर्वस्य विज्ञानमयस्य एषः एव शारीरः आत्मा। शरीरे भवशारीरः, तर्हि शरीरविशिष्टः, शरीरे तादात्म्याध्याससहितः कोऽपि अत्र उच्यते इति किल प्रतीयते। तर्हि मुख्यात्मा इति कथं वक्तुं शक्यते इति अभिप्रायः पूर्वपक्षिणां, वृत्तिकारीयपूर्वपक्षिणाम् अभिप्रायः। अस्य पूर्वस्य विज्ञानमयस्य एष एव शारीर आत्मा य एष आनन्दमयः इत्यर्थः। न च सशरीरस्य सतः प्रियाप्रियसंस्पर्शो वारयितुं शक्यः। शरीराध्यासवतः प्रियाप्रियसंस्पर्शो वारयितुं न शक्यते। तस्मात् संसार्येव अयम् आनन्दमयः आत्मा इत्येवं प्राप्ते, पूर्वपक्षः उपसंह्रियते। एवं प्राप्ते इदम् उच्यते आनन्दमयोऽभ्यासात् इति। अभ्यासः तात्पर्यलिङ्गम् अत्र प्रदर्श्यते। ब्रह्म इति परमात्मा इति अध्याह्रियते, ब्रह्मपदम् अनुषज्यते, अनुवर्तते पूर्वस्मात्, सर्वत्र अनुवर्तते। ईक्षतेर्नाशब्दम् इत्यत्र यथायोग्यं योजनीयं निर्देशाय। अत्र तु ब्रह्म इत्येव, आनन्दमयः ब्रह्मैव। अभ्यासात् आनन्दमयः ब्रह्मैव इत्युक्ते आनन्दमयशब्दवाच्यः, आनन्दमयशब्दप्रतिपाद्यः। वाच्यत्वे तात्पर्यं नास्ति, आनन्दमयशब्दप्रतिपाद्यः। अस्यां श्रुतौ आनन्दमयशब्दप्रतिपाद्यः परमात्मा एव। कुतः? अभ्यासात्। पर एव आत्मा आनन्दमयो भवितुमर्हति। कुतः? अभ्यासात्। परस्मिन्नेव ह्यात्मनि आनन्दशब्दः बहुकृत्वः अभ्यस्यते। बहुवारम् अत्र अभ्यासो वर्तते। कथम्? आनन्दमयं ब्रह्म, आनन्दमयं प्रस्तुत्य रसो वैसः इति तस्यैव रसत्वम् उक्त्वा उच्यते। रसगृह्येवायं लब्ध्वा आनन्दी भवति। अत्र रसशब्देन आनन्दः उच्यते। सोऽपि अभ्यासः, नाम समानार्थकपदान्तरस्य आवर्तनमपि अभ्यास एव। समानार्थकपदान्तरस्य आवर्तनमपि अभ्यास एव इति स्वीकर्तव्यम्। इत्येव नियमः, निर्बन्धो नास्ति। समानार्थकं पदं वा वाक्यं वा यदा पुनः पुनः लभ्यते तर्हि अभ्यासः इत्येव उच्यते। तर्हि अत्र अभ्यासः अस्ति। इमं रसं लब्ध्वा अयं जीवः आनन्दी भवति। इमं रसं नाम कं रसं? परमात्मा स्वरूपानन्दं रूपं रसं। तर्हि आनन्दशब्दः अत्र परमात्मस्वरूपानन्दपरतया प्रयुक्तो वर्तते इति ज्ञायते। अस्मिन्नेव प्रकरणे बहुवारम् अग्रे आनन्दमय, अन्योन्तर आत्मा आनन्दमयः इत्युक्त्वा झटित्येव ब्रह्मस्वरूपानन्दपरतया अनेके शब्दाः। रसं ह्येव, रसम् अयं लब्ध्वा अयं जीवात्मा रसं लब्ध्वा आनन्दी भवति। रसं लब्ध्वा इत्युक्ते परमात्मस्वरूपानन्दं लब्ध्वा इत्यर्थो वक्तव्यः। तर्हि परमात्मस्वरूपानन्दपरतया आनन्दशब्दः प्रयुक्तः। तर्हि एवम् अग्रेपि को ह्येवान्यात् कः प्राण्यात् यदेष आकाशः आनन्दो न स्यात्। अयं
परमात्मा यदेष आकाशः आकाशशब्देन परमात्मा उच्यते ब्रह्म उच्यते तत् आनन्दस्वरूपं यदि न स्यात् तर्हि कोह्येव अन्यात् कः प्राण्यात् अनिति चेष्टते प्राणिति अन्यात् प्राण्य कथं जीवेत इत्यर्थः आनन्दं विना जीवितुं न शक्यते तर्हि आनन्दः कश्चन अपेक्षते एव सः अनुभूयमानः सर्वोपि मात्राम् उपजीवन्ति इति श्रुतेः स्वरूपानन्दस्यैव लेशः तस्य लेशस्य आविर्भावाय विषयापेक्षा वर्तते इति कृत्वा एव विषयेषु आकाङ्क्षा लोके इति किल तस्मात् विषयेच्छापि तन्निमित्तैव इति कृत्वा आनन्दं विना जीवितुं न शक्यते इति निर्णीतं स च आनन्दः ब्रह्मस्वरूपः इत्यपि शास्त्रे स्थितं वर्तते तं च स्वरूपानन्दं पुरस्कृत्य इदानीं तत्र बहुवारम् आनन्दशब्दप्रयोगः अस्मिन्नेव प्रकरणे अग्रे अस्ति तद्दर्शनेन किं ज्ञायते इत्युक्ते अत्रापि आनन्दमयः इत्यत्रापि आनन्दमयशब्देन आनन्दाभिन्नपरमात्मा उच्यते आनन्दस्वरूपः परमात्मा उच्यते स च वक्तव्यः आरम्भे प्रकृतत्वात् इति एष ह्येव आनन्दयाति इत्यपि अस्ति आनन्दयति इत्यर्थः आनन्दयति इति वक्तव्ये छान्दसं रूपम् आनन्दयाति सैषानन्दस्य मीमांसा भवति इत्यत्र एतम् आनन्दमयम् आत्मानम् उपसङ्क्रामति इत्यत्र आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्चन इत्यत्र आनन्दं ब्रह्मेति व्यजानात् इत्यत्र श्रुत्यन्तरेपि विज्ञानम् आनन्दं ब्रह्म इति एवञ्च आनन्दशब्दः ब्रह्मण्येव आनन्दशब्दो दृष्टः श्रुतौ तत्र अस्मिन्नेव प्रकरणे बहुवारं श्रुतौ ब्रह्मण्येव आनन्दशब्दो दृष्टः इदमपि उदाहरणं पश्यतु आनन्दमयम् आत्मानम् उपसङ्क्रामति इति अत्र इदं वस्तुगत्या सिद्धान्तिनां भाष्यकारी मते अनुकूलं भविष्यति परन्तु अत्र किं कर्तव्यम् उपसङ्क्रामति इत्यत्र प्राप्नोति इत्यर्थो वक्तव्यः इदानीं वृत्तिकारमतरीत्या योजनाय किं कर्तव्यम् एतम् आनन्दमयम् आत्मानम् उपसङ्क्रामति प्राप्नोति ब्रह्मप्राप्तिर्भवति इत्यर्थः आनन्दमयम् आत्मानम् इत्युक्ते परमात्मानम् इत्यर्थः परमात्मानं प्राप्नोति मुक्तः न वृत्तिकाररीत्या पक्षकुक्षिप्रविष्टम् एकमेव वाक्यं पक्षकुक्षिप्रविष्टं नाम कोऽर्थः विचारे अधिकरणे विषयत्वेन गृहीतं वाक्यमित्यर्थः यत्र सन्देहो वर्तते यद्वाक्यविषयकः सन्देहः तद्वाक्यम् अत्र अधिकरणे विषयः इति वक्तव्यम् अस्मिन् अधिकरणे विषयवाक्यं किमिति पृष्टे आनन्दमयवाक्यमेव विषयवाक्यम् अन्यत् किमपि विषयवाक्यं न एकं वाक्यं भोः आनन्दमयवाक्यं नाम इदं सर्वं वाक्यं वा नास्ति एकम् आनन्दमयमात्मानं उपसङ्क्रामति न तन्न तदपि न विषयवाक्यं विज्ञानमयाद् अन्योन्तर आत्मा आनन्दमयः तावदेव तस्माद् वा एतस्माद् विज्ञानमयाद् अन्योन्तर आत्मा आनन्दमयः इति इदम् एकमेव वाक्यं विषयवाक्यं तस्य पूर्वं पश्चात् च विद्यमानं वाक्यं विषयवाक्यं न तानि सर्वाणि वाक्यानि आदाय अस्य अर्थः निर्णीयते इत्येव इदमेकमेव विषयवाक्यं तर्हि अस्य वाक्यस्य अर्थं निर्णेतुं परितो विद्यमानं तद्वाक्यं परितः विद्यमानानां वाक्यानाम् अर्थस्तु उपकरोति अभ्यासविधया आनन्दमयं वा आनन्दं वा प्रस्तुत्य कुत्रचित् आनन्दपदस्य अभ्यासः कुत्रचित् आनन्दमयपदस्य अभ्यासः कुत्रचित् आनन्दसमानार्थकपदान्तरस्य प्रयोगेन अभ्यासः इत्येवं अभ्यासरूपेण तात्पर्यलिङ्गेन अत्र निर्णयः कर्तुं शक्यते कः निर्णयः आनन्दमयशब्देन अत्र परमात्मा उच्यते इति मुख्यः आत्मा एव उच्यते इति एवम् आनन्दशब्दस्य बहुकृत्वः ब्रह्मणि अभ्यासात् आनन्दमयः आत्मा ब्रह्म इति गम्यते सिद्धान्तस्तु कृतः इदानीं पूर्वपक्षिणा पृष्टानाम् आक्षेपाणां परिहारो वक्तव्यः एवं तु सुप्रत्ययः
बहु संख्यां बोधयितुम् आवृत्तिं बोधयितुं यत्तूक्तम् अन्नमयाद्यमुख्यात्मप्रवाहपतितत्वाद् आनन्दमयस्य अपि अमुख्यत्वम् इति पृष्टं किल नासौ दोषः आनन्दमयस्य सर्वान्तरत्वात् उत्तरमपि तत्रैव उक्तम् अमुख्यात्मप्रवाहपतितत्वं कदा नियामकं भवति अमुख्यत्वे अन्यं नियामकं नास्ति चेत् अत्र तु नियामकमस्ति सर्वान्तरत्वात् सर्वान्तरं किल इदं कथं सर्वान्तरत्वं ज्ञायते इत्युक्ते इतः परम् अन्यस्य इतः परम् अन्यस्य एतदन्तरस्य एतस्य कश्चित् अन्तरात्मा अन्यः न प्रतिपाद्यते अस्याप्यन्तरात्मा अन्यः कश्चित् न प्रतिपाद्यते इति कृत्वा अत्र समाप्यते निरूपणमिति कृत्वा अयमेव सर्वान्तरः इति अर्थः लभ्यते यद्यपि अयं सर्वान्तरः इति प्रतिपादनाय कश्चित् शब्दो नास्ति परन्तु अर्थादेव लभ्यते एतदनन्तरम् अन्यस्य कस्यचित् अप्रतिपादनात् पञ्चैव सोपानानि वर्तन्ते षष्ठं सोपानं नास्ति तस्मात् अत्र समाप्यते इति आनन्दमयस्य सर्वान्तरत्वात् मुख्यमेव ह्यात्मानम् उपदिदिक्षु शास्त्रं लोकबुद्धिम् अनुसरत् अन्नमयं शरीरम् आत्मानम् अत्यन्तमूढानाम् आत्मत्वेन प्रसिद्धम् अनूद्य मूषानिषिक्तद्रुतताम्रादिप्रतिमावत् ततः अन्तरम् इत्येवं पूर्वेण समानम् उत्तरम् आत्मानम् अनात्मानम् आत्मेति ग्राहयत् प्रतिपत्तिसौकर्यापेक्षया सर्वान्तरं मुख्यम् आनन्दमयम् आत्मानम् उपदिदेश इति श्लिष्टतरं यथा अरुन्धती निदर्शने बह्वीष्वपि तारासु अमुख्यासु अरुन्धतीषु दर्शितासु या अन्या प्रदर्श्यते सा या अन्त्या इत्यस्ति सम्यक् या अन्त्या प्रदर्श्यते सा मुख्यैव अरुन्धती भवति एवम् इह अपि आनन्दमयस्य सर्वान्तरत्वात् मुख्यम् आत्मत्वं स्पष्टं वर्तते सम्यक् निरूपितं पुनः एकवारं पठामः मुख्यमेव आत्मानम् उपदिदिक्षु शास्त्रं मुख्यात्मानम् उपदिश्यैव कृतकृत्यं भवति मुख्यम् आत्मानम् उपदिदिक्षु उपदेष्टुम् इच्छु शास्त्रं तदनुपदिश्य यदि विरमति तर्हि विफलं भविष्यति अतः मुख्यः आत्मा शास्त्रेण कुत्र उपदिश्यते इति अस्माकम् आकाङ्क्षा भवति यतः आरम्भे मुख्यात्मस्वरूपं प्रतिपादितं तदुपदेशाय तस्य उपदेशो नाम निरूपणं निरूप्य प्रदर्शनाय अग्रिमसन्दर्भः आगतः इति ज्ञायते तर्हि मुख्यः आत्मा कस्मिन् वाक्ये आगच्छति इति अस्माकं जिज्ञासा वर्तते इदानीम् आकाङ्क्षा अस्ति तदानीं मुख्यमेव आत्मानम् उपदिदिक्षु शास्त्रं किं करोति प्रथमतः लोकबुद्धिम् अनुसृत्य लोके प्रसिद्धिम् अनुसृत्य किं करोति अन्नमयं शरीरम् अनात्मानम् अत्यन्तमूढानाम् आत्मत्वेन प्रसिद्धम् अत्यन्तमूढानां शरीरमेव आत्मत्वेन प्रसिद्धः इति कृत्वा तदेव अनूद्य मूषानिषिक्तद्रुतताम्रादिप्रतिमावत् मूषानिषिक्तद्रुतताम्रादिप्रतिमा ताम्रप्रतिमां कर्तुं प्रथमतः तत् सदृशं किञ्चित् वस्तुन्तरं निर्मीयते तत् मूषा इत्युच्यते मूषा तत्र तन्मध्ये किं ताम्ररसः तप्तताम्ररसः प्रक्षिप्यते ताम्रद्रवः प्रक्षिप्यते तत्रैव घनीभवति तदाकारं भवति इति वर्तते एवमेव अन्नमयस्य समानाकारेण तस्य अन्तः कश्चन अन्तरात्मा वर्तते इत्युक्त्वा तस्यापि समानाकारः कश्चन अन्तरात्मा तस्याप्यस्ति इत्युक्त्वा एवं क्रमेण आगच्छति तदुच्यते मूषानिषिक्तद्रुतताम्रादिप्रतिमावत् ततः अन्तरम् इत्येवं पूर्वेण समानम् उत्तरम् आत्मानम् अनात्मानम् आत्मा इति अनात्मानमेव आत्मा इति प्रथमतः ग्राहयति श्रुतिः अध्यारोपापवादन्यायेन इति
अनात्मानमेव आत्मा इति प्रथमतः ग्राहयति। किमर्थं? प्रतिपत्तिसौकर्यापेक्षया। आदावेव इदम् उच्यते चेत् नावगम्यते इति कृत्वा प्रतिपत्तिसौकर्यं पुरस्कृत्य श्रुतिः एवं करोति। तर्हि अन्ते सर्वान्तरं मुख्यम् आनन्दमयम् आत्मानम् उपदिदेश। यद् अन्ते उपदिश्यते सः मुख्यः आत्मा इति अवश्यं ज्ञातव्यम् इति श्लिष्टतरं युक्ततरम् इत्यर्थः। यथा लोके अरुन्धती इति दर्शने इदं मया पूर्वमेव उक्तं। बह्वीष्वपि तारासु अमुख्यासु अरुन्धतीषु दर्शितासु या अन्त्या प्रदर्श्यते, अन्ते या प्रदर्श्यते सा मुख्यैव अरुन्धती भवति। एवम् इहापि आनन्दमयस्य सर्वान्तरत्वात् मुख्यम् आत्मत्वम् इति जातं। यत्तु ब्रूषे प्रियादीनां शिरस्त्वादिकल्पना अनुपपन्ना मुख्यस्य आत्मनः इति, तस्य प्रियमेव नास्ति तर्हि प्रिये शिरस्त्वकल्पना कथं कर्तुं शक्यते? प्रियम् इति किञ्चित् अस्ति चेत् परमात्मनः तस्य प्रियं शिरः इति वक्तुं शक्येत, कल्पनं कर्तुं शक्येत। तन्नास्ति किल, कथं तर्हि परमात्मा इत्युच्यते इति पूर्वपक्षिणा पृष्टं। तत्र समाधानम् अतीतानन्तरोपाधिजनिता सा न स्वाभाविकी इत्यदोषः। अतीत अनन्तर उपाधिजनिता, अतीत अनन्तर इत्युक्ते अव्यवहितपूर्व इत्यर्थः। अनन्तरं नाम अव्यवहितं, पश्चादिति नाम इतः परम् इत्यर्थो नास्ति। अनन्तरं नाम अन्तरशून्यं, व्यवधानशून्यम्, अव्यवहितम्। अव्यवहितत्वं पश्चादपि भवति, पूर्वं चेदपि भवति, उभयमपि अनन्तरमित्येव। अतीत अनन्तर उपाधिजनिता इत्युक्ते पूर्व उपाधिषु यथा प्रतिपादनं तद्वदेव अत्रापि प्रतिपादनीयम् इति कृत्वा प्रतिपादितं। तावदेव तत्र स्वाभाविकं नास्ति इति कृत्वा दोषो नास्ति। पूर्व उपाध्यनुसारेण अन्तिमपर्यायेपि प्रियशिरस्त्वादिकम् उक्तम् इति। एवञ्च अन्तिमस्य पदार्थस्य आनन्दमयपदार्थस्य ब्रह्मरूपत्वेपि आनन्दमयः ब्रह्मैव इति स्वीकारेपि तस्य स्वाभाविकं प्रियशिरस्कत्वम् अस्ति चेदेव खलु ब्रह्मत्वभङ्गः। स्वाभाविकं प्रियशिरस्कत्वं यदि श्रुत्या उक्तं स्यात् चेत् तस्य परमात्मत्वभङ्गः स्यात्। परमात्मत्वं वक्तुं न शक्यते इति भवता वक्तव्यं स्यात्। परन्तु स्वाभाविकं प्रियशिरस्कत्वम् अत्र न उच्यते, किन्तु पूर्व उपाधिकल्पना जनितम् औपाधिकमेव प्रियशिरस्कत्वं श्रुत्या विवक्षितम् इति कृत्वा तत्तु वक्तुं शक्यते इति कृत्वा दोषो नास्ति इति। पूर्वं किमुक्तमासीत्? प्रियं वस्तुगत्या अपेक्षते तत्र शिरस्त्वं कल्प्यते इति। तन्मास्तु, प्रियशिरस्कत्वमेव कल्प्यताम्। प्रियमपि तत्र स्वाभाविकं मास्तु, शिरः अपि स्वाभाविकं मास्तु। प्रियम् अन्यत्र स्वाभाविकमस्ति, शिरः अन्यत्र स्वाभाविकमस्ति। तदादाय प्रियशिरस्कत्वम् अस्मिन् कल्प्यते इत्यस्तु परमात्मनि। तस्मात् तस्य वास्तविकं प्रियं नास्ति किल, वास्तविकं शिरः नास्ति किल, कथं अत्र परमात्मा गृह्यते इति न प्रष्टव्यम्। उपाध्यन्तरम् आदाय प्रियशिरस्कत्वं कल्प्यते इति श्रुत्यर्थो वर्णितम् इत्येव। तदेव पक्षी कल्प्यते, पक्षिरूपकमादाय इदं प्रकरणं प्रवर्तते। व्योम्नि गच्छन् पक्षी इव तत्र हृदयगुहायां गूढं तत्त्वं गृहीतुं कश्चन पक्षी गच्छति इति वद। पक्षी नाम पक्षित्वेन वर्णनं कृत्वा सः एवं अन्तरं सर्वान्तरं परमात्मानं अवगच्छति इतिवत् श्रुतेः काव्यकल्पनवत् कल्पनमस्ति। अत एव तत्र पुच्छं यत् सर्वं निरूपितं। पुच्छं मध्यभागः, शिरः, पक्षः सर्वम् अस्ति। अस्ति इत्युक्ते कल्पनमेव। तत्र कल्पनं किमर्थं नाम केवलं बोधनार्थमित्येव न,
उपासनार्थमपि अवान्तरम् उपासनविधानमपि अस्ति अवान्तरम् उपासनविधानमस्ति मुख्यं तु इदम् उपासनं न प्रकरणं तु उपासनप्रकरणं न इदं प्रकरणं तत्त्वबोधनाय प्रवृत्तमेव प्रकरणं न तु उपासनप्रकरणं तत्त्वबोधनाय प्रवृत्तेपि प्रकरणे प्रसङ्गादुपासनविधानमस्ति तथा च तत्त्वबोधनप्रक्रियायामपि प्रसङ्गादुपासनविधान औपैकतया किञ्चित् कल्पनं तु भवति तस्य कल्पनस्य द्वेधा उपयोगः तत्त्वनिरूपणेपि उपयोगः अस्ति उपासनेपि उपयोगः अस्ति इत्येवं रीत्या निरूपणीयं तथा च स्वाभाविकं नास्ति इदम् अतः परमात्मत्वं घटते इति शरीरत्वमपि शारीरत्वमपि आनन्दमयस्य अन्नमयादिशरीरपरम्परया प्रदर्श्यमानत्वात् अन्नमयादिशरीरपरम्परया अन्नमयस्य यत् स्वरूपं तदेव अस्यापि अन्नमयस्य आत्मा विज्ञानमयः इति किल उच्यते तर्हि विज्ञानमयस्य शरीरं भवति अन्नमयकोशः अन्नमयस्य आत्मा प्राणमयः इति यदा उच्यते प्राणमयस्तु आत्मा तस्य शरीरम् अन्नमयः इदानीं प्राणमयस्य आत्मा मनोमयः इति यदा उच्यते तस्य मनोमयस्य शरीरं प्राणमयः एवं रीत्या आगच्छति तावदेव अत्रापि अस्ति इति इदमपि औपाधिकमेव अस्तु मुख्यं मास्तु मुख्यत्वे प्रमाणाभावे औपाधिकत्वमस्तु तावता परमात्मा नोच्यते इति किमर्थं वक्तव्यं परमात्मनः अपि औपाधिकरूपप्रतिपादनम् अस्ति किल तद्वदेव इदमपि गृह्यताम् औपाधिकं किञ्चित् रूपं प्रतिपादितम् इत्येतावता ब्रह्म न इति तु न वक्तुं शक्यते बहुत्र इदं तु न अप्रसिद्धम् औपाधिकं रूपं सर्वत्र प्रतिपादिते ब्रह्मणि इति इत्यपि नास्ति शुद्धमेव ब्रह्म उपाधिद्वारा प्रतिपादिते इति उपलक्षितं स्वरूपमिति पर्यन्तं यदा नीयते तदा शुद्धमेव ब्रह्म उपाधिस्तु परिचायकः प्रसङ्गादुपासनार्थो वा शुद्धस्यापि उपाधिप्रतिपादनं किमर्थम् इत्युक्ते प्रसङ्गाद् विहितस्य उपासनस्य उपयोगाय इति वा वक्तव्यम् इति अत्र मुख्यम् इदं प्रकरणं तु उपासनप्रकरणम् इति नोच्यते किमर्थं नाम उपासनविधिर्नास्ति मुख्यस्य परमात्मनः अत्र उपासनविधिर्नास्ति नाम उपासनं वक्तुमेव इदं सर्वं प्रतिपाद्यते इति तु न तत्त्वस्वरूपं बोधयितुमेव यतः उपक्रमानुसारात् ब्रह्मविदाप्नोति परम् इत्युपक्रमः वर्तते शुद्धस्यैव ब्रह्मणः स्वरूपलक्षणं वर्तते इत्यादि दर्शनेन अत्र प्रकरणमिदम् उपासनप्रकरणं न इति ज्ञायते तथापि मध्ये प्रसङ्गादुपासनविधानं भवति तदौपैकतया अथवा तत्त्वबोधन औपैकतया वा शुद्धस्यापि ब्रह्मणः औपाधिकं रूपं किञ्चित् पुरस्कृत्य उपदिशति इति कथने दोषो नास्ति एवञ्च आनन्दमयः इत्यत्रापि यद्यपि औपाधिकं रूपं किञ्चित् उच्यते तथापि आनन्दमयपदार्थः परमात्मा एव भवितुमर्हति इति निर्णयः निर्बाधः लभ्यते जातं किल न तु पुनः साक्षादेव शारीरत्वं संसारिवत् संसारिणः यथा साक्षादेव शारीरत्वं वर्तते आध्यात्मिकतादात्म्यसम्बन्धेन शरीरवत्वं संसारिणः वर्तते तदत्र न विवक्षितं तस्मात् आनन्दमयः पर एव आत्मा आनन्दमयः इति वृत्तिकारैः सिद्धान्तः कृतः श्वः अग्रे ओम